श्रीरङ्गनाथपादुकासहस्रं पद्धति 8 निर्यातनापद्धतिः अनुष्टु अभिषेकोत्सवात् तस्माद्यस्या निर्यातनोत्सवः अत्यरिच्यतां वन्दे भव्यां भरतदेवताम् उपजाति उपास्यवर्षाणि 14मुत्तारिकामुत्तरकोसलस्थाः सनन्दनाद्यैरपि दुर्विगाहं सान्दानिकं लोकमवापुरग्र्यं पादावनि प्रत्ययितो हनूमान् सीतामिव त्वां चिरविप्रयुक्तां प्रणम्य पौलस्त्यरिपोरुदन्तं विज्ञापयामास विनीतवेषः तवाभिषेकान् मणिपादरक्षे मूले निषेकादिव वृद्धियोग्यात् जहुस्तदैव त्रिदशाङ्गनानां प्रम्लानदां पत्रलताङ्कुराणि रथोद्धता सर्वतस्त्वदभिषेकवासरे सम्यगुद्धृतसमस्तकण्टके राघवस्य विपिनेषु पादुके यत्र कामगमदा व्यवस्थिता किं चतुर्दशभिरेव वत्सरैर्नित्यमेव मणिपादुके युवां पादयोस्त्रिभुवनाधिराजयोर्यौवराज्यमधिगच्छदं स्वयं वसन्ततिलकम् रामस्य राक्षसवधत्वरितस्य काले पादावनि प्रकटयन्निव पार्ष्णिगुप्तिम् आचित्रकूटमधिगम्य शशंस वार्तामव्याहदत्वदभिषेकमृदङ्गनादः भद्राणि देवि जगदां प्रतिपादयिष्यन् प्रागेव येन भवतीं भरतोऽभ्यषिञ्चद मन्ये कपीश्वरविभीषणयोर्यथावत् सन्धन्यते स्म तदयेव किलाभिषेकः संभिद्यमानतमसा सरयूपनीतैः संवर्धितस्तव शुभैरभिषेकतोयैः मन्ये बभूव जलधिर्मणिपादरक्षे रामास्त्रपावकशिखाभिरशोषणीयः पादावनि त्वदभिषेचनमङ्गलार्थं भेरीशदं भृशमदाढ्यत यत्प्रतीतैः आकर्ण्य तस्य सहसा तुमुलं निनादं लङ्काकपाटनयनानि निमीलितानि तापोद्गमस्त्वदभिषेकजलप्रवाहैरुत्सारितस्त्वरितमुत्तरकोसलेभ्यः लेभे चिराय रघुपुङ्गवपादरक्षे लङ्कावरोधसुदृशां हृदयेषु वासम् आवर्जितं विधिविदा मणिपादरक्षे पद्मासनप्रियसुतेन पुरोहितेन आसीन्निदानमभिषेकजलं त्वदीयं नक्तञ्चरप्रणयिनी नयनोदकानां देवि त्वया स्नपनसम्पदि संश्रितायां दग्धे पुरे दशमुखस्य वलीमुखेन आसीत् ततः प्रभृति विश्वजनप्रदीदमभ्योऽग्निरित्यविदधं वचनं मुनीना आयोध्यकैस्त्वदभिषेक समिद्धहर्षैरात्मापिदाश्रुतिसुखं ननु ते तदानीं रामस्य राक्षसशिरोलवनेऽप्यशाम्यन्
येषां ध्वनिर्विजयशङ्खरवो बभूव। मालिनी प्रथयितुमभिषेकं पादुके तावकीनं दुरितशमनदक्षे दुन्दुभौ ताड्यमाने सपदि परिगृहीतं साध्वसं देवि नूनं दशवदनधूनां दक्षिणैर्नेत्रकोशैः रघुपतिपदरक्षे रत्नपीठे यदा त्वामखिलभुवनमान्यामभ्यषिञ्चद्वसिष्ठः दशमुखमहिषीभिर्देवि बाष्पायिताभिस्तनयुगमभिषेक्तुं तत्क्षणादन्वमंस्थाः। शार्दूलविक्रीडितम् रामास्त्राणि निमित्तमात्रमिह ते लब्धाभिषेका स्वयं रक्षस्तत्क्षपयाञ्चकार भवती भद्रासनस्थायिनी यद्दोष्णामदिवेलदर्पदवधुज्ज्वालोष्मलानां तदा निष्पिष्टैः कलधौतशैलशिखरैः कर्पूरचूर्णायितम् श्रुत्वैवं हनुमन्मुखाद्रघुपदेः प्रत्यागतिं तत्क्षणादासीदद्भरदानुवर्तनवशादारूढकुम्भस्थलां कालोन्निद्रगदुष्णदानमदिरामाद्यद्विरेफध्वनिश्लाघाचाडुभिरस्तुतेव भवतीं शत्रुञ्जयकुञ्चरः। वसन्ततिलकम् प्रत्यागतस्य भवतीमवलोक्य भर्तुः पादारविन्दसविधे भरतोपनीतां पूर्वाभिषेकविभवाभ्युचितां सपर्यां मध्ये सदा मकृतमैथिलराजकन्या सम्प्रेक्ष्य मैथिलसुधा मणिपादरक्षे प्रत्युद्गतस्य भवतीं भरतस्य मौलौ निर्दिश्य सा निभृतमञ्चलिना पुरस्तात्तारादिका प्रियसखीरशिषत्प्रणन्तुम् तुल्येऽपि देवि रघुवीरपदाश्रयत्वे पूर्वाभिषेकमधिगम्य गरीयसी त्वं तेनैव खल्वभजदां मणिपादरक्षे रक्षप्लवङ्गमपदी भवतीं स्वमूर्ध्ना निर्वृत्तराक्षसचमो मृगया विहारो रङ्गेश्वरस्य खलु राघववंशगोप्ता वंशक्रमादुपनदं पदमाददानो मान्यं पुनस्त्वयि पदं निदधे स्वकीयम् तत्तादृशोश्चरणयोः प्रणिपत्य भर्तुः पौरास्त्वया विधृतयोः प्रतिपन्नसत्त्वाः प्राप्ताभिषेकविभवामपि पादुके त्वामानन्दबाष्पसलिलैः पुनरभ्यषिञ्चन् मादस्त्वयैव समये विषमेऽपि सम्यग् राजन्वतीं वसुमतीमवलोक्य रामः सञ्जीवनाय भरतस्य समग्रभक्ते सत्यप्रतिश्रवतयैव चकार राज्यम् पादावनिप्रतिगतस्य पुरीमयोध्यां पौलस्त्यहन्तुरभिषेकजलार्द्रमूर्तेः अंसे यथार्हमधिवास्य निजैर्यशोभिः कस्तूरिकेव निहिता वसुधा त्वयैव यासौ चतुर्दशसमाः प्रतिविप्रयुक्ता विश्वम्भरा भगवती विधृता भवत्या विन्यस्यतां रघुपतेर्भुजशैलशृङ्गे भूयोऽपि तेन सहितां भवती बभार निस्तीर्णदुःखजलधेरनखस्य देवी
त्वत्सम्प्रयुक्तरघुनाथपदान्वयेन सद्यः सनन्दनमुखैरपि दुर्निरीक्षा साम्राज्यसम्पदपरा भरतस्य जज्ञे निर्गत्य देवि भरताञ्जलिपद्ममध्याद्भूयः समागतवती पुरुषोत्तमेन पद्मेव भद्रमखिलं मणिपादरक्षे प्रादुश्चकार भवती जगदां त्रयाणाम्। मालिनी रघुपतिमधिरोप्य स्वोचिते रत्नपीठे प्रगुणमभजधास्त्वं पादुके पादपीठं तदपि बहुमदिस्ते तादृशी नित्यमासीत् खनु खलु महितानां कल्प्यते तारतम्यम्। गीति अनुवृत्तरामभावशङ्गे निर्विष्टचक्रवर्तिपदाम् अधुनापि रङ्गनाथः सचमत्कारं पदेन भजति त्वाम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे अष्टमी निर्यातना पद्धतिः।